नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। इदानीम् अग्निहोत्राद्यधिकरणम् शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। अग्निहोत्रादितु तत्कार्यायैव तद्दर्शनात् इति सूत्रम्। एतावत्पर्यन्तं सञ्जातं खलु? पूर्वम् अनारब्ध अधिकरणं सम्यक्। पुण्यस्यापि अश्लेषविनाशयोः अघन्यायः अतिदिष्टः। सः अतिदेशः सर्वपुण्यविषयः इत्याशङ्क्य प्रतिवक्ति अग्निहोत्रादि इति तुशब्दः आशङ्काम् अपनुदति। भवतु अत्र इतः पूर्वं तृतीयाध्यायस्य चतुर्थे पादे एकम् अधिकरणम् आगतम्। आग्नीन्धनाद्यधिकरणम्। आग्नीन्धनादि तद्व्यपदेश सूत्रं किमपि अस्ति, इदानीं स्मृतौ नास्ति। तत्र अयं विचारः कृतः, इदानीं ज्ञानं कर्म अपेक्षते वा न वा इति। नाम ज्ञानस्य कर्मापेक्षा अस्ति वा न वा इति विचारः। तत्र फले अपेक्षा नास्ति, किन्तु उत्पत्तौ अपेक्षा वर्तते इति प्रतिपादितं। नाम ज्ञानेन मोक्षरूपे फले जननीये ज्ञानेन मोक्षरूपे फले जननीये कर्मणाम् अपेक्षा नास्ति, किन्तु ज्ञानस्य उत्पत्तौ कर्मणाम् अपेक्षा वर्तते इति तत्र आग्नीन्धनाद्यधिकरणे निरूपितं वर्तते खलु। इदानीं स्मृतौ अस्ति वा? नाम ज्ञानार्थकर्माणि अस्ति खलु। इदानीं ज्ञानार्थकर्मविषये इदानीं चिन्ता। इदानीं कर्मणाम् अश्लेषविनाशौ उक्तौ। कर्मणाम् अश्लेषविनाशौ यदि, तर्हि कर्मणां ज्ञानार्थत्वं कथम् इति मध्ये शङ्का आगच्छति। कर्म न कर्तव्यं भवति, ज्ञानार्थं कर्म न कर्तव्यं भवति, यतः ज्ञानोत्पत्तौ सत्यं कर्म सर्वं व्यर्थं भवति। अवगतम्? इदानीं मया ज्ञानोत्पत्तिपर्यन्तं बहु अतीव कर्म आयासेन कृतं। तदनन्तरम् इदानीं ज्ञानार्थं कर्माणि कृतानि, किन्तु कर्म कृत्वा कृत्वा ज्ञानोत्पत्त्यनन्तरं तत् कर्म सर्वं व्यर्थं दग्धं सञ्जातम्। इदानीं दाहार्थं कुतः तत्र कर्म कर्तव्यम्? अतीव आयासेन कुतः कर्म कर्तव्यं? ज्ञानोत्पत्त्यनन्तरम् अवश्यं तस्य दाहः भवत्येव इति शङ्कायां नाम तत्र विचारः किञ्चित् क्रियते। पश्यतु, पुण्यस्यापि अश्लेषविनाशयोः अघन्यायः अतिदिष्टः। अघस्य यथा अश्लेषविनाशौ तथा पुण्यस्यापि इति पूर्वम् उक्तम्। सः अतिदेशः सर्वपुण्यविषयः इत्याशङ्क्य प्रतिवक्ति। सर्वेषां पुण्यकर्मणां इयमेव गतिः इत्याशङ्क्य तत्र वदति अग्निहोत्रादि इति। तुशब्दः आशङ्काम् अपनुदति। यन्नित्यं कर्म वैदिकमग्निहोत्रादि तत् तत्कार्यायैव भवति। अग्निहोत्रादि तु तत्कार्यायैव भवति। तदेव पश्यतु, तत्कार्यायैव भवति। ज्ञानस्य यत् कार्यं तदेव अस्यापि कार्यम् इत्यर्थः। कुतः? तमेतं वेदानुवचनेन ब्राह्मणा विविदिशन्ति यज्ञेन दानेन इत्यादि दर्शनात्। अत्र भ्रमः न स्यात्।
अत्र विचार्यमाणः विषयः कः इत्युक्तौ नित्यकर्मणां ज्ञानार्थत्वम् उक्तं खलु। इदानीं ज्ञानार्थकर्मणां तेषां ज्ञानेन अश्लेषविनाशौ भवतः। तर्हि इदानीं ज्ञानार्थं कर्म कर्तव्यं वा न वा इति पुनः आशंका आगता तस्य। तादृशशङ्कानिवृत्त्यर्थं किञ्चित् प्रकारान्तरेण विचारः अत्र चलति। भवतु अत्र नाम अधिकरणस्य स्वरूपं किञ्चित् पृथक् भाति, किन्तु सारः अन्यः अत्र ज्ञातव्यः। नाम अत्र अधिकरणस्वरूपं कथं वर्तते इत्युक्तौ काम्यानि कर्माणि यानि सन्ति तेषामेव कर्मणां ज्ञानेन दाहः अश्लेषश्च। यत्तु नित्यं कर्म वर्तते ज्ञानार्थं कर्म तस्य तु अश्लेषविनाशौ न भवतः इति। अस्य नाम नाम अनेन किमुक्तं भवति? नाम ज्ञानेन नित्यकर्मणां दाहो न भवति इत्यनेन किमुक्तं? तत्र तात्पर्यं किं स्यात् इत्युक्तौ नित्यकर्मणां नाम ज्ञानार्थत्वेन कृतं यन् नित्यं कर्म तस्य फलम् अपूर्वं न। यथा काम्यकर्मणां ज्योतिष्टोमादीनाम् अपूर्वं किञ्चित् उत्पद्यते, अपूर्वद्वारा स्वर्गजनकत्वं तस्य, तद्वत् ज्ञानार्थत्वेन कृतं यद्यन् नित्यं कर्म तस्य तु स्वतः पृथक् फलान्तरं किमपि नास्ति, अपूर्वं वा अन्यद्वा किमपि तत्र फलं नास्ति। सम्यक्। एवञ्च तत्र अश्लेषः न वक्तव्यः। यदि ज्ञानफलातिरेकेण फलम् अन्यन् नास्ति तस्य, तर्हि अश्लेषो वा विनाशो वा तस्य नैव वक्तव्यः, अपेक्षा नास्ति इति। अवगतम्? अत्र आशयः अवगतः खलु? अत्र किमुच्यते इति। तदेव इदानीं चिन्त्यते। अग्निहोत्रादितु यन्नित्यं कर्म तस्य तु अश्लेषविनाशौ न भवतः इति सिद्धान्तः अत्र। यन्नित्यं कर्म वैदिकम् अग्निहोत्रादि तत्कार्यायैव, तत्कार्याय नाम ज्ञानकार्यायैव। ज्ञानस्य यत् कार्यं तदेव अस्यापि कार्यं। ज्ञानस्य कार्यं किं? मोक्षः। तदेव ज्ञानार्थत्वेन कृतस्य कर्मणोऽपि नित्यकर्मणोऽपि। कथं ज्ञायते इदं? तमेतं वेदानुवचनेन ब्राह्मणा विविदिशन्ति यज्ञेन दानेन तपसा अनाशकेन। अत्र यज्ञेन दानेन इति सर्वमपि कर्म विवक्षितम्। अत्र वेदानुवचनेन यज्ञेन दानेन तपसा अनाशकेन इति कर्म सामान्यं विवक्षितं। नाम नित्यं कर्म नाम तत्तदाश्रमेषु प्रसिद्धं नित्यं कर्म विवक्षितम्। एवञ्च नित्यकर्मणां ज्ञानार्थत्वेन क्रियमाणानां मोक्षार्थत्वादेव तेषाम् अश्लेषविनाशो न भवतः इति न वक्तव्यः इत्यत्र तात्पर्यम्। ननु ज्ञानकर्मणोः विलक्षणकार्यत्वात् कार्यैकत्वानुपपत्तिः। कार्यैकत्वं, कार्यं नाम अत्र फलम् इति। नाम ज्ञानस्य फलमन्यत्, क्रियायाः कर्मणः फलमन्यत् भवति। कर्मणश्च फलं चतुर्विधम् इति पूर्वं चिन्तितं खलु। आप्यं, विकार्यम्, उत्पाद्यं, संस्कार्यम् इति। एवञ्च आप्तिर्वा विकारो वा संस्कारो वा अथवा प्राप्तिः इति चतुष्टयं कर्मणां फलं। ज्ञानस्य तु तादृशं फलं किमपि न भवति। ज्ञानस्य तु अज्ञाननिवृत्तिरेव फलं भविष्यति। अतः ज्ञानफलम् अन्यत्, क्रियाफलम् अन्यत् इति लोके प्रसिद्धं वर्तते। लोके न सर्वत्र प्रसिद्धं। शङ्कराचार्यरेव इतः पूर्वं प्रदर्शितं समन्वयाध्याये। तर्हि अत्र पुनः ज्ञानकर्मणोः कार्यैकत्वं नाम फलैक्यं कथं वक्तुं शक्यते? तत्र समन्वयाध्याये नाम चतुर्थसूत्रे प्रथमसूत्रे च ज्ञानकर्मणोः स्वभावभेदः, फलभेदः इत्यादिकं बहु प्रदर्शितं खलु। इदानीं फलैक्यं कथं वक्तुं शक्यते इति चेत् नैषदोषः। ज्वरमरणकार्ययोरपि दधिविषयोः गरुडमन्त्रसंयुक्तयोः तृप्तिपुष्टिकार्यदर्शनात्
तद्वत् कर्मणोऽपि ज्ञानसंयुक्तस्य मोक्षकार्योपपत्तेः। एतादृशं वाक्यं पूर्वपक्षे प्रक्षिप्तम् आचार्यैः तैत्तिरीयभाष्ये। पुनः तदेव नाम सादृश्यं वर्तते, नाम अर्थैक्यं नास्ति, वाक्यसादृश्यं वर्तते, तद्वदामि। अर्थं पश्यामः। इदानीं यदा अस्माकं ज्वरसूचना वर्तते तदा यदि अस्माभिः दधि भुज्यते तर्हि दधिवशात् ज्वरः आयाति। यदि शर्करां तत्र योजयित्वा शर्कराभिः सह दधि भुज्यते तर्हि ज्वरस्य शान्तिः, ज्वरस्य क्षयः भवति, ज्वरनाशः। एवमेव इदानीं विषस्वीकारे किं भवति, मरणं भवति खलु। किन्तु गरुडमन्त्रसंयुक्त विषस्वीकारेण म्रियमाणस्य पुनरुज्जीवनं भविष्यति इति वदन्ति। तत्र तान्त्रिकः कश्चन विषयः सः भवतु, इदानीं तथा कैरपि न क्रियते तथा, किन्तु पूर्वं तथा आसीत्। गरुडमन्त्रसंयुक्तविषसेवनेन म्रियमाणस्य पुनरुज्जीवनम्, एवं दधिसेवनेन ज्वरः आयाति, शर्करासंयुक्तदधिसेवनेन ज्वरः अपगच्छति। एवं अन्यसंयुक्तस्य कार्यान्तरजनकत्वं दृश्यते खलु। एवमेव कर्मणाम् उक्तचतुष्टयहेतुत्वमेव वर्तते, नाम उत्पत्ताप्ति विकार संस्काराः एव फलभेदाः दृश्यन्ते यद्यपि, तथापि ज्ञानसंयुक्तस्य कर्मणः मोक्षहेतुत्वं कथञ्चित् वक्तुं शक्यते। किन्तु अत्र बुद्धौ इदं स्थापनीयं, पूर्वपक्षिणां यद् ज्ञानकर्मसमुच्चयः अभिप्रेतः, सः ज्ञानकर्मसमुच्चयः अन्यः, नाम ज्ञानेन सह कर्मापि कर्तव्यम् इति। नाम सन्न्यासः इति आश्रम एव नास्ति, ज्ञानोत्पत्त्यनन्तरमपि कर्म कर्तव्यमेव, अवश्यं कर्तव्यं, कर्म नैव त्याज्यम् इति ज्ञानकर्मसमुच्चयवादिनाम् अभिप्रायः। तैरपि इदम् उदाहरणं स्वीक्रियते। किन्तु अत्र आचार्यैः किमुच्यते, ज्ञानकर्मसमुच्चयः आचार्याणाम् अभिमतो नास्ति। तर्हि किमत्र अभिप्रेतम् इत्युक्तौ, ज्ञानं प्रधानं, तत्र अङ्गभूतानि आरादुपकारकाणि कर्माणि इति आचार्याणामेव वाक्यम्। आरात् नाम दूरे स्थित्वा उपकारकाणि भवन्ति कर्माणि, तदस्ति खलु। नाम प्राक् बीजावापात् कर्षणं, तदनन्तरम् अकर्षणं। क्षेत्रे बीजावापात् प्राक् कर्षणं क्रियते, तदनन्तरं कर्षणं त्यज्यते। तद्वत् चित्तशुद्ध्याद्युत्पत्तिपर्यन्तमेव कर्म, तदनन्तरम् अकर्म इति एका व्यवस्था वर्तते। भवतु, सः अन्यः विचारः। इदानीं ज्ञानकर्मसमुच्चयाभिप्रायेण आचार्यैः नोक्तम् इति बुद्धौ स्थापनीयम्। भवतु, एवञ्च अत्र तद्वत् कर्मणोऽपि ज्ञानसंयुक्तस्य मोक्षकार्योपपत्तेः ज्ञानसंयुक्तस्य कर्मणः मोक्षफलकत्वम् उपपद्यते इत्युक्तं परम्परया, तद्दृष्टौ स्थापनीयम्। ननु अनारभ्यो मोक्षः कथमस्य कर्मकार्यत्वम् उच्यते। इदानीं मोक्षः अनारभ्यः, नाम उत्पत्तिसहिष्णुत्वं नास्ति, मोक्षस्य उत्पाद्यत्वं न सम्भवति। तर्हि कर्मकार्यत्वं कथं, कर्मकार्यम् उत्पाद्यमिति वक्तव्यं, तत्तु न सम्भवति खलु इत्युक्तौ तत्र वदन्ति नैषदोषः आरादुपकारकत्वात् कर्मणः। अत्रैव आगतं, कर्मणाम् आरादुपकारकत्वमेव अङ्गीक्रियते, समुच्चयः अत्र नाभिप्रेतः। ज्ञानस्यैव हि प्रापकं सत्कर्म प्रणाड्य मोक्षकारणम् इत्युपचर्यते। अवगतं, ज्ञानस्य प्रापकं सत्, प्रापकं नाम ज्ञानोत्पादकं, ज्ञानोत्पत्तौ सहकारी भवति कर्म चित्तशुद्धिसम्पादनद्वारा, तदपि प्रणाड्या एव, साक्षात् नास्ति। कर्म साक्षात् ज्ञानं न उत्पादयति, यतः कर्म प्रमाणेषु न परिगण्यते। कर्म नाम प्रमाणं न, प्रमाणमेव ज्ञानं जनयिष्यति। एवञ्च कर्म परम्परया ज्ञानोत्पत्तौ उपयुज्यते इति कृत्वा ज्ञानकार्ये मोक्षेऽपि प्रणाड्या कर्मापेक्षा वर्तते इति बुद्धौ स्थापयित्वा उपचर्यते मोक्षकार्यत्वं, मोक्षफलकत्वं
कर्मणाम् उपचर्यते इति। अत एव च अतिक्रान्तविषयमेतत् कार्यैकत्वाभिधानम्। नाम कार्यैकत्वाभिधानमपि एतादृशविषयं बुद्धौ स्थापयित्वा एव, न हि ब्रह्मविदः आगाम्यग्निहोत्रादि सम्भवति अनियोज्य ब्रह्मात्मत्व प्रतिपत्तेः शास्त्रस्य अविषयत्वात्। नाम कार्यैकत्वं नाम अत्र अभिप्रायः अस्माभिः चिन्तितः खलु। नाम अश्लेषविनाशौ साक्षात् अत्र नोच्यते, किन्तु अन्यः एव अत्र विषयः उच्यते, अश्लेषविनाशौ न वक्तव्यौ, तत्र चर्चापेक्षा एव नास्ति इति। सः विषयः इदानीम् आचार्यैः आनीयते। ब्रह्मविदः इदानीं ज्ञानोत्पत्तेः प्राक् चित्तशुद्ध्यादि सम्पादनार्थं नित्यं कर्म कर्तव्यं। चित्तशुद्ध्याद्युत्पादनानन्तरं तदपि नापेक्षते सन्न्यासस्वीकारे सति। एवञ्च ज्ञानोत्पत्तेः प्राक् सन्न्यासकाले एव कर्मणाम् उपेक्षा नास्ति चेत् ज्ञानोत्पत्त्यनन्तरं कर्मणाम् उपेक्षा आगच्छति वा? नैव आगच्छति। किञ्च ज्ञानोत्पत्त्यनन्तरम् एकात्मभावः तस्य आगच्छति। नाम ब्रह्मैव सः भवति। ब्रह्मणः अनियोज्यत्वात् इदानीम् अयमपि ब्रह्मज्ञानी शास्त्रनियोज्यो न भवति। शास्त्रेण त्वमिदं कुरु इति शास्त्रेण नियोक्तुं न शक्यते। तथा ब्रह्मैव अयं सञ्जातो भवति। सम्यक् तदेव अनियोज्य ब्रह्मात्मत्व प्रतिपत्तेः शास्त्रस्य अविषयत्वात् अयं शास्त्रविषयो न भवति। सगुणासु तु विद्यासु कर्तृत्व अनतिवृत्तेः सम्भवति आगाम्यप्यग्निहोत्रादि, तस्यापि निरभिसन्धिनः कार्यान्तराभावात् विद्यासङ्गत्युपपत्तिः भवतु। एवञ्च निर्गुणविद्यायां तु कर्मैव न सम्भवति अनियोज्यत्वात्। सगुणविद्यासु तु तस्य अनियोज्य ब्रह्मात्मतावगमः न जातः खलु। इदानीं सगुणोपासनां यः करोति सः अहम् उपासकः अयम् उपास्यः इति उपास्योपासकभेदं बुद्धौ स्थापयित्वा एव उपासनां करोति। अतः तद्विषये आगच्छति, नियोज्यत्वम् आगच्छति। अतः तस्य तु भवतु नाम यथा इतरेषामिव तस्यापि नित्याग्निहोत्रं कर्तव्यमेव भवति, तत्र गत्यन्तरं नास्ति उपासकानां। यदि इयम् उपासना अपि ज्ञानार्थत्वेन क्रियते तर्हि परम्परया ज्ञानम् उत्पादयति इति कृत्वा अत्रापि ज्ञानाङ्गत्वं आगच्छति इति अन्ते उक्त्वा अत्र स्थापयन्ति। एवञ्च कर्म वा भवतु उपासना वा भवतु ज्ञानोद्देशेन क्रियते चेत् मोक्षार्थत्वं परम्परया वक्तुं शक्यते। एवञ्च यदि मोक्षार्थत्वं तदा ज्ञानेन सह फलैक्यं वर्तते इति कृत्वा तद्विषये अश्लेषविनाशौ न चिन्तनीयौ इत्येव सिद्धान्तस्य तात्पर्यं भवतु। अत्र कोऽपि अस्ति वा, सन्देहः अस्ति वा? नास्ति आचार्य। अग्रे गच्छामो वा? आम्। इतोपि सूत्रान्तरमस्ति अत्र। भवतु। किं विषयं पुनरिदम् अश्लेषविनाशवचनं, किं विषयं वा अधः विनियोगवचनम् एकेषां शाखिनां तस्य पुत्रादायमुपयन्ति सुहृदस्साधुकृत्यां द्विषन्तः पापकृत्याम् इति। अतः उत्तरं पठति। भवतु। इदानीम् अत्र अश्लेषविनाशौ इत्युक्तौ खलु। अश्लेषविनाशौ किम् अभिप्रेत्य उक्तं नाम कीदृशं कर्म अभिप्रेत्य ज्ञानोत्तरं तत् कर्म नश्यति, इदं कर्म अश्लेषं प्राप्नोति इति किं कर्म कीदृशं कर्मवृन्दम् अभिप्रेत्य तत्र उक्तम् इति एका शङ्का। द्वितीया तु शङ्का, एकं वाक्यं ब्रह्मज्ञानप्रकरणे ब्रह्मविद्याप्रकरणे एव श्रूयते। किमिति? तस्य पुत्रा दायमुपयन्ति सुहृदः साधुकृत्यां द्विषन्तः पापकृत्याम् इति। इदानीं तस्य इत्युक्तौ
इदानीं ब्रह्मविद्याप्रकरणात् एवं स्वीकुर्मः ब्रह्मज्ञानिनः इति तस्य ज्ञानिनः पुत्राः ज्ञानिनः ये पुत्राः सन्ति ते दायमुपयन्ति नाम तस्य स्वपितुः यद्यत् स्थलादिकं वर्तते यद्यदस्ति तत्सर्वं दायम् उपयन्ति तस्य सुहृदः ब्रह्मज्ञानिनः सुहृदः साधुकृत्यां पुण्यं यद्वर्तते पुण्यं सर्वं ते स्वीकुर्वन्ति सुहृदः एवं ये द्विषन्तः भवन्ति ते ज्ञानिनः यत् पापं सर्वं वर्तते तत्सर्वं स्वीकुर्वन्ति भवतु इदानीं किं सञ्जातं ब्रह्मज्ञानिनः यत् सञ्चितं कर्म वर्तते तत्र पुण्यं सर्वम् एकत्र गच्छति पापं सर्वम् अपरत्र गच्छति इदानीम् अत्र विनाशः अवगम्यते वा विनाशो नाम कः स्यात् इदानीं मम लाकर् मध्ये 1000 रूपीस् वर्तते 1000 रूप्यकं वर्तते कथञ्चित् अग्निः पतितः तत्र दग्धं वर्तते 1000 रूपीस् नोट् 2000 रूपीस् नोट् दग्धम् इदानीं तन्नष्टम् इति वक्तुं शक्यते इदानीम् अन्यः आगत्य तत्सकाशात् स्वीकृत्य गतवान् इदानीं तत् नष्टमिति वक्तुं न शक्यते अन्यत्र गतं खलु नष्टं नाम कुत्रापि नास्ति भस्मान्तं सञ्जातं किन्तु अत्र पुण्यपापादिकम् अन्यत्र जीवान्तरे गच्छति न दाहं प्राप्नोति खलु तर्हि भस्मान्तं भवति इतिवत् कथम् उपदिश्यते तर्हि केषां कर्मणाम् अत्र ज्ञानेन दाहः इति तु निर्णयः कर्तव्यः तत्र उच्यते अतोऽन्यापि ह्येकेषाम् उभयोः इति अतः अग्निहोत्रात् अग्निहोत्रादेः नित्यात् कर्मणः अन्यापि हि अस्ति साधुकृत्या या फलमभिसन्धाय क्रियते तस्याः एव विनियोगः उक्तः एकेषां शाखिनां सुहृदसाधुकृत्याम् इति तस्याः एव च इदम् अघवत् अश्लेष विनाश निरूपणम् इतरस्याप्येवम् असंश्लेषः इति एवं जातीयकस्य काम्यस्य कर्मणः विद्यां प्रति अनुपकारकत्वे सम्प्रतिपत्तिः उभयोरपि जैमिनि बादरायणयोः आचार्ययोः भवतु अत्र दाहविषये विचारः तथा नास्ति अयं विचारः वर्तते इदानीं अघवत् अश्लेषः विनाशश्च पुण्यविषये उक्तः खलु अघवत् अश्लेषः भवति विनाशश्च भवति पुण्यमपि इति इदानीं पुण्यं नाम किं नित्यकर्म समुपार्जितम् इदानीं नित्यकर्म समुपार्जितस्य मोक्षफलकत्वात् तस्य अश्लेषविनाशो न चिन्तनीयो इति पूर्वसूत्रे उक्तम् इत्युक्तौ तत्र वदन्ति नित्यकर्मातिरेकेण काम्यं कर्म इति पृथक् वर्तते तादृशकाम्यकर्मणा समुपार्जितं यत् पुण्यं वर्तते तस्य अघवत् अश्लेषः विनाशश्च भवतः इति अस्मिन् विषये उभयोः सम्मतिर्वर्तते उभयोः नाम तत्र पूर्वमीमांसायाः आचार्यः जैमिनिः एवं उत्तरमीमांसायाः आचार्यः बादरायणः उभयोरपि अस्मिन् विषये सम्मतिर्वर्तते भवतु मया मध्ये आरब्धं खलु तत्र सुहृदसाधुकृत्यां दुषन्तः पापकृत्याम् इति वस्तुतः तत्र एते माध्वसम्प्रदायः वर्तते खलु माध्वसम्प्रदायिनाम् अयं विचारः वर्तते एवमेव स्वीकुर्वन्ति इति नाम ज्ञानिनः ये भवन्ति ज्ञानिनं ये दुष्यन्ति नाम ज्ञानिनं निन्दया ये भर्त्सयन्ति तेषां तदीय पुण्यसङ्क्रमणं भवति ये तु नमस्कारादिना अभ्यर्चयन्ति तेषां ज्ञानिसम्बद्ध पुण्यसङ्क्रमः भवति इति द्वैतसिद्धान्तानुसारेण वर्तते किन्तु अद्वैतसिद्धान्तानुसारेण तथा विचारः कुत्रापि निर्दिष्टरूपेण कुत्रापि नास्ति अत्रापि पुण्यपापादिकं गच्छति इत्युक्तौ स्वतः
नाम इदानीं ज्ञानिनः निन्दा एव स्वतः पापजनकः। एवञ्च ज्ञानिनां नमस्कारकृत्यं यद् वर्तते, नाम ज्ञानिनम् उद्दिश्य नमस्कारं यत् क्रियते तत् स्वयं पुण्यजनकं वर्तते। तत्र सङ्क्रमणम् इत्यादिकं किमपि नास्ति सिद्धान्ते। स्वतः ज्ञानाग्निना तत्सर्वं दग्धं भवति इत्येव अभिप्रायः। अत्र तु यथाश्रुतार्थमादाय किञ्चित् विचारः कृतः। नाम अत्र सूत्रे प्रथमसूत्रे यदुक्तम् अग्निहोत्रादि तत्कार्यायैव इति, तद्विषये एव विचारः कृतः। अग्निहोत्रादिकं यदि तत्कार्यायैव भवति तर्हि कस्य पुण्यकर्मणः ज्ञानेन नाशः, कस्य पुण्यकर्मणः ज्ञानेन अश्लेषः इति सन्देहे सति अग्निहोत्रादि नित्यकर्मातिरिक्तं काम्यं कर्म यद् वर्तते तस्यैव अश्लेषविनाशौ इति अत्र द्वितीयसूत्रे निर्णयः कृतः इति ज्ञातव्यम्। भवतु अत्र कन्फ्यूजन् किमपि न जातं खलु? सम्यगेव अवगतं वा? अथवा कन्फ्यूजन् अस्ति चेत् किञ्चित् स्पष्टं करोमि। अवगतं वा? आं महोदय। भवतु। यदेव विद्येति सार्धचतुर्वादनपर्यन्तं कुर्मो वा? आम्। भवतु। अनन्तरम् अधिकरणं यदेव विद्येति। समधिगतमेतत् अनन्तराधिकरणे नित्यम् अग्निहोत्रादिकं कर्म मुमुक्षुणा मोक्षप्रयोजनोद्देशेन कृतम् उपात्तदुरितक्षय हेतुत्वद्वारेण सत्त्वशुद्धिकारणतां प्रतिपद्यमानं मोक्षप्रयोजन ब्रह्माधिगम निमित्तत्वेन ब्रह्मविद्यया सह एककार्यं भवति इति संक्षेपेण एकस्मिन् वाक्ये सर्व सिद्धान्तसारः प्रतिपादितः अत्र आचार्येण। तद् ज्ञातव्यं। किं भवति? नित्यम् अग्निहोत्रादिकं मुमुक्षुणा मोक्षप्रयोजनोद्देशेन यदि क्रियते तर्हि कृतं तत् नित्याग्निहोत्रादिकं किं भवति इत्युक्तौ उपात्तदुरितक्षयद्वारा सत्त्वशुद्धिकारणतां प्राप्नोति। एवं सत्त्वशुद्धिकारणतां प्रतिपद्यमानं तत् कर्म मोक्षप्रयोजनं, नाम मोक्षप्रयोजनकं यत् मोक्षप्रयोजनकः यः ब्रह्माधिगमः ब्रह्मज्ञानं, तादृशब्रह्मज्ञाननिमित्तत्वेन ब्रह्मविद्यया सह एककार्यं, नाम समानफलजनकं, ब्रह्मविद्यया सह समानफलजनकं भविष्यति इति। अनन्तरं पुनः पठतु इदं वाक्यं, समीचीनं वाक्यमिदं, बुद्धौ स्थापनीयम् इति एतावत्पर्यन्तम् अस्माभिः चिन्तयित्वा ज्ञातमिदं सर्वं। तत्र अग्निहोत्रादि कर्माङ्गव्यपाश्रय विद्यासंयुक्तं केवलञ्च वर्तते। य एवं विद्वान् विजानाति, य एवं विद्वान् जुहोति, य एवं विद्वान् शंसति, य एवं विद्वान् गायति। तस्मादेवं विदमेव ब्राह्मणं कुर्वीत नानेवं विदम् तेनोभो गुरुतो यश्चैतदेवं वेद यश्चन वेद। भवतु। सर्वत्रापि किमुच्यते इत्युक्तौ कर्माङ्गव्यपाश्रय उपासना सहितम् उपासनारहितञ्च। नाम इदानीम् अग्निहोत्र वेलायाम् अग्निहोत्रं यदा करोति तदा अग्निहोत्र सम्बद्ध विषयेषु अस्माभिः उद्गीतोपासना चिन्तिता खलु, तद्वत् अग्निहोत्राङ्गजातं यद्यद् वर्तते तत्र अङ्गेषु उपासनानि पृथक् विहितानि। एवञ्च अग्निहोत्राङ्गेषु क्रियमाणं यदुपासनं तादृश उपासना सहितम् अग्निहोत्रं कर्म, उपासनारहितम् अग्निहोत्रं कर्म, उभयथापि कर्तुं शक्यते। उदाहरणतया एवं स्वीकुर्मः। इदानीम् अग्निहोत्रे यः अग्निर्दृश्यते, अग्नौ क्वचित् एवं वैश्वानरध्यानं कर्तव्यं, नाम विराट् पुरुषध्यानम् अग्नौ कर्तव्यम्। एवं क्रियते चेत् तत् पूर्वं यदेव विद्यया अत्र उच्यते, अग्रे उच्यते। इदानीम् अग्नौ विराट् पुरुषध्यानपूर्वकं यदि अग्निहोत्रं क्रियते तर्हि तद् उपासना संयुक्तम् इत्युच्यते।
तादृश उपासनां विना केवल मन्त्रादिना अग्नौ आहुतिप्रक्षेपः इति उपासनारहितमपि अग्निहोत्रं वर्तते। द्वेधा अवगतं खलु? एकं तु उपासना संयुक्तम्, अपरं तु उपासनारहितं। द्वेधा अवगतं वा? उपासना अग्निहोत्रद्वयम् आम्। अवगतं खलु? एवञ्च अग्निहोत्रद्वयम् उपासनासहितम् उपासनारहितं च इति द्विविधम् उपनिषत्सु श्रूयते। तत्र इदानीं चिन्ता अस्ति। इत्येवमादिवचनेभ्यः विद्यासंयुक्तमस्ति, केवलमपि अस्ति अग्निहोत्रं, तत्रेदं विचार्यते। किं विद्यासंयुक्तमेव अग्निहोत्रादिकं कर्म मुमुक्षोः विद्याहेतुत्वेन तया सह एककार्यं प्रतिपद्यते, न केवलम्, उत विद्यासंयुक्तं केवलञ्च अविशेषेण इति। तत्र जागरूकतया द्रष्टव्यम्। विद्यासंयुक्तम् अग्निहोत्रादि वर्तते खलु, तादृश विद्यासंयुक्त नाम विद्या नाम उपासना, उपासना संयुक्त कर्मांगावबद्धा उपासना या वर्तते, तादृश उपासना संयुक्तम् अग्निहोत्रादिकमेव ज्ञानार्थं भवितुमर्हति, ज्ञानेन सह एककार्यं भवितुमर्हति। उपासना रहितम् अग्निहोत्रादिकं ज्ञानार्थं नोपयुज्यते, ज्ञानेन सह एककार्यं भवितुं नार्हति इति पूर्वः पक्षः इति एका कोटिः। द्वितीया कोटिर्वर्तते अविशेषेण विद्यासंयुक्तं विद्यारहितं, नाम उपासना संयुक्तम् उपासनारहितम् उभयमपि अग्निहोत्रादिकं कर्म विद्यया सह एककार्यं भवति, नाम मोक्षहेतुर्भवत्येव इति। इदानीं कः पक्षः ग्राह्यः इति जिज्ञासा। कुतः संशयः? तमेतमात्मानं यज्ञेन विविदिशन्ति इति यज्ञादीनाम् अविशेषेण आत्मवेदनाङ्गत्वेन श्रवणात् विद्यासंयुक्तस्य च अग्निहोत्रादेः विशिष्टत्वावगमात्। तमेतं वेदानुवचनेन ब्राह्मणा विविदिशन्ति इति मन्त्रः वर्तते खलु, तस्मिन् मन्त्रे वेदानुवचनेन ब्राह्मणा विविदिशन्ति यज्ञेन दानेन इति वर्तते। तत्र उपासना संयुक्तेन यज्ञेन उपासना संयुक्तेन दानेन इति विशेषणं नास्ति। अतः अविशेषश्रवणात् ब्रह्मज्ञानार्थत्वेन क्रियमाणम् अग्निहोत्रादि उपासना संयुक्तं भवेत्, उपासना रहितं च भवेत्, तत्र अविशेषो नास्ति इति एका कोटिः। द्वितीया कोटिः कथम् आगच्छति इत्युक्तौ, विद्यासंयुक्तं कर्म नाम उपासना संयुक्तम् अग्निहोत्रादि कर्म विशिष्टं बलवत् भवति इति वर्तते। एवञ्च बलवतः एव ज्ञानसाधनत्वं वक्तव्यम्। अतः उपासना संयुक्तस्यैव तज्जनकत्वम् इति अपरा कोटिः भवतु इति। संशयः कुतः आगतः इति एतावत्पर्यन्तम् अवगतं खलु। किं तावत् प्राप्तं? तत्र निर्णयः कः इति चेत् तत्र पूर्वपक्षे एवं वदति, विद्यासंयुक्तमेव कर्म अग्निहोत्रादि आत्मविद्याशेषत्वं प्रतिपद्यते, न विद्याहीनं, विद्योपेतस्य विशिष्टत्वावगमात् विद्याहीनात् यद् अहरेव जुहोति तदः मृत्युमपजयत्येवं एवं विद्वान् इत्यादि श्रुतिभ्यः बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय इत्यादि स्मृतिभ्यश्च इत्येवं प्राप्ते ब्रूमः। भवत् तत्र पश्यतु, नाम वस्तुतः अत्र अर्थान्तरे वर्तते वाक्यं, प्रकृते योजयित्वा पूर्वपक्षी वदति यया बुद्ध्या युक्तः पार्थ कर्मबन्धं प्रहास्यसि, नाम बुद्ध्या युक्तं, बुद्धि नाम उपासना इति पूर्वपक्षिणाम् अभिप्रायः, बुद्ध्या उपासनया युक्तं कर्म यद्वर्तते तेनैव कर्मणा कर्मबन्धं प्रहास्यसि इति। नाम उपासना संयुक्तस्यैव कर्मणः ज्ञानार्थत्वम् इत्यवगम्यते। एवं दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय, बुद्धियोगात् कर्मणः अन्यत् बुद्धिहीनं कर्म नाम उपासनाहीनं कर्म दूरेण हि अवरं, दूरेण वर्तते, अवरं तत् अत्यन्तं निकृष्टं वर्तते इति उपासना संयुक्तस्य कर्मणः विशिष्टत्वप्रतिपादनात् विद्यासंयुक्तमेव कर्म ज्ञानार्थं भवितुमर्हति इति पूर्वपक्षिणाम् अभिप्रायः। तत्र सिद्धान्तः उच्यते,
यदेव विद्ययेति हि यदेव विद्ययेति हि इति मन्त्रप्रतीकम् मन्त्रस्य प्रतीकत्वेन उदाहरणत्वेन प्रदर्शनं तत्र तत्र उच्यते सत्यमेतत् विद्यासंयुक्तं कर्म अग्निहोत्रादिकं विद्याहीनात् कर्मणः अग्निहोत्रात् विशिष्टं सत्यं विद्याहीनात् उपासनाहीनात् अग्निहोत्रादि कर्मणः सकाशात् तदपेक्षया उत्कृष्टं विशिष्टं भवितुमर्हति विद्यासंयुक्तं कर्म भवतु नाम विद्वानिव ब्राह्मणः विद्याहीनात् ब्राह्मणात् भवतु कश्चन इदानीं उभौ ब्राह्मणौ स्तः एकस्तु विद्याहीनः वर्तते अपरस्तु विद्यासम्पन्नः सर्वे आगत्य कं पूजयन्ति विद्याहीनं सः ब्राह्मणः इति मत्वा ब्राह्मणम् आगत्य न पूजयन्ति खलु विद्यां दृष्ट्वा विद्यायुक्तमेव आगत्य गौरवादिकं कुर्वन्ति कथञ्चित् तथा लोके दृश्यते एवमेव यद्यद् अग्निहोत्रादिकं कर्म तत् विद्यासंयुक्तं चेत् उत्कृष्टं विद्याहीनं चेत् किञ्चित् निकृष्टं भवितुमर्हति तत्र सन्देहो नास्ति तथापि न अत्यन्तम् अनपेक्षं विद्याहीनं कर्म अग्निहोत्रादिकं भवतु विद्याहीनत्वमात्रेण तस्य अत्यन्तम् अनपेक्षा वक्तुं न शक्यते कस्मात् तमेतमात्मानं यज्ञेन विदिशन्ति इत्यविशेषेण अग्निहोत्रादेः विद्याहेतुत्व श्रवणात् तत्र अविशेषेण श्रवणात् विद्यारहितम् उपासनारहितमपि कर्म ज्ञानार्थं भवितुम् अर्हत्येव तत्र सन्देहः नास्ति ननु विद्यासंयुक्तस्य अग्निहोत्रादेः विद्याहीनात् विशिष्टत्वावगमात् विद्याहीनम् अग्निहोत्रादि आत्मविद्याहेतुत्वेन अपेक्षमेव इति युक्तम् इति न युक्तम् नाम उपासनायुक्तात् कर्मणः अपेक्षया उपासनारहितं कर्म निकृष्टमिति कृत्वा तस्य ज्ञानाङ्गत्वं नैव वक्तव्यं चेत् नैष दोषः तथा न वक्तव्यं नैतदेवं विद्यासहायस्य अग्निहोत्रादेः विद्यानिमित्तेन सामर्थ्यातिशयेन योगात् आत्मज्ञानं प्रति कश्चित् कारणत्वादिशयः भविष्यति तथा विद्याहीनस्य इति युक्तं कल्पयितुम् भवतु अत्र सिद्धान्ते कः सिद्धान्तः कः उच्यते सिद्धान्ते अभिप्रायः कः इति प्रथमतः चिन्तयामः इदानीं उपासनासहितम् अग्निहोत्रं वा भवतु उपासनारहितम् अग्निहोत्रं वा भवतु ज्ञानोद्देशेन मुमुक्षुणा यदि क्रियते तर्हि अवश्यं तत् ज्ञानार्थं भवितुमर्हति कुतः इत्युक्तौ नित्यकर्मणां तादृशस्वभावः वर्तते दुरितनिबर्हणं दुरितक्षयहेतुत्वं नित्यकर्मणां वर्तते मोक्षमुद्दिश्य यदि करोति तर्हि अवश्यं ज्ञानप्रतिबन्धकदुरितानां नाशो भवति नाशानन्तरं चित्तशुद्धिः भवति चित्तशुद्धिसम्पादनद्वारा ज्ञानरहित उपासनारहितकर्मणामपि अस्ति उपयोगः ज्ञाने यदि तत् कर्म यदि तत् नित्यं कर्म नाम ज्ञानप्रतिबन्धकदोषक्षपणार्थत्वेन क्रियमाणं तत् कर्म यदि उपासना संयुक्तं भवति तर्हि इतोधिक बलवत्तया शीघ्रं तत्र दुरितक्षयो भवति दुरितक्षये सति प्रतिबन्धापकमः शीघ्रं भवति खलु अतः शीघ्रं विद्योत्पद्यते इति तत्र विशिष्ट कार्यस्य विशिष्टमेव कार्यं भवितुमर्हति नाम कालविषये नाम अत्र विशिष्टत्वं नाम ज्ञाने फले भेदो नागच्छति किन्तु शीघ्रं ज्ञानमुत्पद्यते विलम्बेन ज्ञानमुत्पद्यते इति काले एव तत्र वैलक्षण्यम् अस्ति फले ज्ञानस्वरूपे तु वैलक्षण्यं नागच्छति सम्यक् एतादृश वैजात्यमात्रेण तत्र सम्भवति अतः पृथक् अन्यं न कल्पनीयं किञ्चित् न तु यज्ञेन विविदिशन्ति इत्यत्र अविशेषेण आत्मज्ञानाङ्गत्वेन श्रुतस्य अग्निहोत्रादेः अनङ्गत्वं शक्यम् अभ्युपगन्तुं तथा हि श्रुतिः न तु अभ्युपगन्तुं शक्यते इति सिद्धान्तिवाक्यम् इदानीम् अविशेषेण
यज्ञेन दानेन विविदिशन्ति इति विद्याङ्गत्वं नाम विद्यार्थत्वं सर्वेषां कर्मणाम् अवगतं नित्यकर्मणाम् इदानीं नित्यकर्मस्वपि यत् विद्यासंयुक्तं वर्तते नाम उपासनासंयुक्तं यद् वर्तते तस्यैव ज्ञानाङ्गत्वम् इति नियमः कर्तुं न शक्यते अविशेषश्रवणादेव अविशेषश्रुतेः अविशेषश्रुत्या यदवगतम् अङ्गत्वं तस्य अङ्गत्वस्य सङ्कोचः अत्र कर्तुं न शक्यते इत्यभिप्रायः। मध्ये यदि नावगम्यते तर्हि पृच्छतु, चिन्ता नास्ति। विदिशन्तु। तथा हि श्रुतिः यदेव विद्यया करोति श्रद्धया उपनिषदा तदेव वीर्यवत्तरं भवति इति। अत्र यदेव विद्ययेति इति मन्त्रप्रतीकमित्युक्तं खलु। मन्त्रप्रतीकेन इदम् अवगम्यते। तत्र पश्यतु, यदेव विद्यया करोति श्रद्धया उपनिषदा तदेव वीर्यवत्तरं भवति। वीर्यवत्तरं नाम दृढतरं। नाम अत्र अन्यस्य इदानीम् एवं चिन्तयतु, कश्चन इदानीं साक्षात् वेदान्तं पठितुम् आगतः कश्चन विद्यार्थी। तदा उच्यते सम्यक् भवान् वेदान्तं पठितुम् आगतः, तत्त्वं ज्ञातुं प्रभवति, किन्तु यदि तर्काध्ययनमपि करोति तर्हि इतोपि विशिष्टत्वम् आगच्छति। नाम वादग्रन्थादिषु विशिष्टता भवति। वादग्रन्थादिकं झटिति अवगन्तुं शक्नोति इति कश्चन वदति। इदानीं तत्र पश्यतु, यदि तर्काध्ययनम् अकृत्वा आगच्छति तर्हि सः तत्त्वं ज्ञातुं प्रभवति। संस्कृतभाषा आगच्छति चेत् संस्कृतभाषा माध्यमेन तत्त्वं ज्ञातुं सः प्रभवति। किन्तु तर्काध्ययनं यदि करोति, तर्कशास्त्राध्ययनं, तर्हि तस्य विशिष्टता एवञ्च तर्कशास्त्राधीतस्य तर्कशास्त्रे निष्णातस्य विशिष्टत्वम् उक्तम् इत्येतावन्मात्रेण अन्यस्य वेदान्तसारः नावगम्यते इति वक्तुं तु न शक्यते खलु। एवमेव उपासनासंयुक्तस्य अग्निहोत्रादेः विशिष्टत्वम् उक्तम् इत्येतावन्मात्रेण उपासनारहितस्य कर्मणः ज्ञानार्थत्वं नास्ति, मोक्षार्थत्वं नास्ति इति वक्तुं शक्यते वा? नैव शक्यते। तदेव अत्र वदन्ति। एकं निमिषम्। तदेव वीर्योत्तरं भवति इति विद्यासंयुक्तस्य कर्मणः अग्निहोत्रादेः वीर्यवत्तरत्व अभिधानेन स्वकार्यं प्रति किञ्चिदतिशयं ब्रुवाणा विद्याविहीनस्य तस्यैव तत्प्रयोजनं प्रति वीर्यवत्तरत्वं दर्शयति। अवगतम्? एवञ्च विद्यासंयुक्तस्य वीर्यवत्तरत्वं विद्याहीनस्य तु तादृशवैशिष्ट्यं न भवति इत्येव तत्र प्रतिपाद्यते। कर्मणश्च वीर्यवत्वं तत् स्वप्रयोजन साधन प्रसहत्वं नाम स्वप्रयोजनं साधयितुं सहते, नाम शीघ्रं सम्पादयिष्यति इत्यभिप्रायः। तस्मात् विद्यासंयुक्तं नित्यम् अग्निहोत्रादि विद्याहीनञ्च उभयमपि मुमुक्षुणा मोक्षप्रयोजनोद्देशेन इह जन्मनि जन्मान्तरे च प्राज्ञानोत्पत्तेः कृतं यत् तत् यथा सामर्थ्यं ब्रह्माधिगम प्रतिबंध कारण उपात्त दुरित क्षय हेतुत्वद्वारेण ब्रह्माधिगम कारणत्वं प्रतिपद्यमानं श्रवण मनन श्रद्धा तात्पर्याद्यन्त अंतरंग कारणापेक्षं ब्रह्मविद्यया सह एककार्यं भवति इति स्थितम्। वाक्यमिदम् अवगतं खलु। एवञ्च विद्यासंयुक्तं विद्याहीनम् उभयमपि कर्म ज्ञानार्थं भवितुमर्हति। कथं भवितुमर्हति? इह जन्मनि जन्मान्तरे वा मुमुक्षुणा कृतं तत् ज्ञानोत्पत्तेः प्राक् कृतं प्रतिबन्धकीभूत उपात्त दुरितक्षयद्वारा ब्रह्माधिगम कारणत्वं प्रतिपद्यते। नाम दुरितक्षये सति चित्तशुद्धिरागच्छति, चित्तशुद्ध्या श्रवणमनननिध्यासनादिकं कृतं चेत् तत्र विद्यया सह एककार्यत्वमपि आगच्छति इति।
भवतु सन्देहाः सन्ति चेत् पृच्छन्तु आम् अधिकरणमिदं महोदय आम् पृच्छतु सन्देहः अस्ति वा न इदानीं नास्ति महोदय भवतु तर्हि अत्र समापयामो वा अधिकरणं समाप्तं खलु भवतु श्वः पश्यामः आम् अत्र स्थापयामः अस्तु हम्म। अस्तु नमो नमः महोदय भवतु। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि यः सर्वविद्यास्वरूपाङ्काम् शारदां प्रणमाम्यहम् शारदां प्रणमाम्यहम्